सर्वानन्दं सर्वतोमुखं भद्रं प्रत्योगुरुसुरनाम्यहो श्रों नमः बुद्धिदाभ्यं महादेवं श्रीनेत्रं शोक्रविग्रहं बलन्दं श्रयादुष्टं श्रीं श्रों ह्रीं हरिं भजे गङ्गान्तवेत्रदेवेदङ्गगणाश्रयविग्रहं जनादस्न विश्वाण्डं श्रीं श्रों ह्रीं हरिं भजे होत्रेक्षणं वेदं विवक्षक्षयेक्षितं विश्वम्भरं विरोवाक्षं श्रीं श्रों ह्रीं हरिं भजे गणानाथं दयानाथं दीनबन्धुं जगत्पुरं गणकोलाहलं धीरं श्रीं श्रों ह्रीं हरिं भजे मन्द्रराजासनारूढं मार्ताण्डोज्ज्वलदेकदं मणिरत्नकिरीटाढ्यं श्रीं श्रों ह्रीं हरिं भजे आहाहूक्वादिगन्धर्वैः स्तूयमानमदाम्बुज उग्रलोपधरं देवं श्रीं श्रों ह्रीं हरिं भजे विधिवेदप्रदं वीरं विघ्ननाशं रमापतिं वत्सखड्गधरं वीरं श्रीं श्रों ह्रीं हरिं भजे विष्णुशब्दस्तम्भं दुष्टराक्षरनाशनं दुर्निरीक्षं दुराधर्षं श्रीं श्रों ह्रीं हरिं भजे जलत्पावकसङ्काशं ज्वालामालामुखाम्बुजं दार्ढ्यनाशनं श्रीयुतं श्रीं श्रों ह्रीं हरिं भजे लम्बेजदेवनाथं दीर्घवृत्तं महाभुजं लक्ष्यालिङ्गितवक्षस्कं श्रीं श्रों ह्रीं हरिं भजे मन्त्रे भूतजलस्पृष्टं धर्मवैकुण्ठनायकं मन्त्रजापकसान्निध्यं श्रीं श्रों ह्रीं हरिं भजे सर्वाण्डकोशमाराध्यं सर्वाण्डान्तरवासिनम् अष्टादशकण्ठभैरुण्डं श्रीं श्रों ह्रीं हरिं भजे गोमराक्षवज्राणां समदष्टैर्मुखे स्थितं षड्वक्षरं व्याघ्रं श्रीं श्रों ह्रीं हरिं भजे मुनिमानसञ्चारं भुक्त्यभक्त्यवरप्रदम् अयासञ्ज्ञानदातारं श्रीं श्रों ह्रीं हरिं भजे कंशत्सकगगनो वेदम् अमराविदलोकं सर्वेश्वरप्रदं लोढं श्रीं श्रों ह्रीं हरिं भजे सुगोरक्षणं परं भूतं भूतोत्साडनपरम् आञ्जनेयमुखं वीरं श्रीं श्रों ह्रीं हरिं भजे इदवर्णं दीर्घनासं नागाभरणभूषितं गरुडास्यं महाधीरं श्रीं श्रों ह्रीं हरिं भजे हं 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 शब्दसहितं मानवाराधनोत्सुकं मल्लोकवस्कं भेदग्धं श्रीं श्रों ह्रीं हरिं भजे भीमाक्षनासिको वेदं वेदग्धहरतत्परं हरणेन्द्रमुत्सङ्गं श्रीं श्रों ह्रीं हरिं भजे षड्भक्तपूजिताङ्गराक्षं दुष्टगोरभुजमण्डलं वमनाङ्गं महादत्तं श्रीं श्रों ह्रीं हरिं भजे अङ्गारगिरिधरं ज्ञानमूर्तिं भरावतिं वराहाङ्गं उदाराङ्गं श्रीं श्रों ह्रीं हरिं भजे सर्वभयज्ञं सर्वभूतानां प्रह्लादाभीष्टदायिनो सिंहस्तम्भसम्भोग्यं श्रीं श्रों ह्रीं हरिं भजे चापरं विप्रं परिवाणशमनिं भजे वामनं रूपमास्थाय श्रीं श्रों ह्रीं हरिं भजे योगं क्षत्रियाणां मुग्धस्निग्धमुखाम्बुजं चावलज्ञं वरं देवं श्रीं श्रों ह्रीं हरिं भजे शक्तयुक्तबोधं दुष्करावणमर्दनं रामं यवनवत्नाक्षं श्रीं श्रों ह्रीं हरिं भजे जुं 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 वेणुनादं ब्रह्मरुद्रादिसेवितं यशोदाधनगं कृष्णं श्रीं श्रों ह्रीं हरिं भजे जुं जुं वेणुनादं ब्रह्मरुद्रादिसेवितं यशोदाधनगं कृष्णं श्रीं श्रों ह्रीं हरिं भजे हरिनाक्षं मज्ञरोः गच्छनाशनतत्परं ज्वालामालपूरिताङ्गं श्रीं श्रों ह्रीं हरिं भजे नारायणं महादात्मं महाभीष्टप्रदायको दक्षिणवनं शान्तं श्रीं श्रों ह्रीं हरिं भजे युडङ्कारसंयुक्तं शान्तिधन्वानवीश्वरवास्ताभरणो वेदं श्रीं श्रों ह्रीं हरिं भजे स्मरणमात्रेण भूतवेदालराक्षसाः प्रणगम्यान्ते श्रीं श्रों ह्रीं हरिं भजे अम्बीधरानं सर्वेषु वरदं वरयाम्यहं वायुभूतं लक्ष्मीशं श्रीं श्रों ह्रीं हरिं भजे ॐ श्रों नमः भारद्वाजकृतं स्तोत्रं मन्त्रजावर्णसम्भवो जगत्पठनमात्रेण सर्वदुःखविनाशनो अवश्यं जगद्वश्यं सर्ववश्यं भवेत् ध्रुवं भूतप्रेतपिशाचानि व्याधिर्भक्षण
विद्यः विद्यार्थे लभते विद्यात् धनार्थे लभते धनो सर्वार्थी सर्वमाप्नोति मोक्षार्थी मोक्षमाप्नुयात् यं यं कामयते चित्तं तं तं प्राप्नोति निश्चयो ॐ श्रों नमः